पताक त्रिपताको अर्धपताक कर्तरीमुखः मयूरास्यो अर्धचन्द्रश्च अराळ शुकतुण्डकः मुष्टिश्च शिखराख्यश्च कपित्त कटकामुखः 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 सूची चन्द्रकला पद्मकोश सर्पशिरस्तथा मृगशीर्ष सिंहमुखः काङ्गुलश्च अलपद्मकः चतुरो भ्रमरश्चैव हंसास्यो हंसपक्षकः सन्दंशो मुकुलश्चैव ताम्रचूड त्रिशूलकः इति असंयुतहस्तानाम् 28 रीरिता।